अभिवादये अयमहमस्मि तेजप्रकाशः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखवार्ताः। ट्रम्प इत्येतस्य ईरान देशाय 48 होरासु होर्मुज़ पोतमार्गम् उद्घाटनाय प्रत्यादेशः। ईरान देशेन ट्रम्प इत्येतस्य प्रत्यादेशः तावत् निरस्तः। ईरान देशात् प्रायः 350 भारतीयाः मत्स्यपालकाः सुरक्षितं प्राप्ताः स्वदेशं। ते आर्मेनिया इत्येतस्य मार्गेण आनीताः भारतम्। विदेशमन्त्री डॉक्टर एस जयशंकरः आर्मेनिया देशस्य प्रकटितवान् आभारम्। पञ्चप्रदेशेषु निर्वाचन प्रचाराभियानं चरमस्तरे। प्रधानमंत्री मोदी कूच बिहार जनपदे जनसभया पश्चिम बंगाल राज्ये कुर्यात् भाजपा दलस्य प्रचाराभियानस्य आरम्भम्। टीएमसी इति दलस्य नेतुः अभिषेक बनर्जी इत्येतस्यापि सन्ति जनसभाः आयोजिताः। केन्द्र प्रशासनं करोति पेट्रोल डीजल एलपीजी इत्येतेषाम् इन्धनानाम् उपलब्धिं सुनिश्चेतुं सततं प्रयत्नम्। समुद्वेगपरात् क्रयणात् अवशेष्टुं प्रदीयन्ते सततं परामर्शाः। हिमाचल प्रदेशे संजाता दुर्घटना। कुल्लू स्थाने खात्यां पतिता पर्यटकानां लोकबसयानं। 4 जनाः तत्र दिवङ्गताः, 14 चापि सन्ति व्रणिताः। संयुक्त राज्य अमेरिका देशस्थ राष्ट्रपतिः डोनाल्ड ट्रम्प इत्यसौ अधिकाधिकं 48 घण्टावधौ होर्मुज़ स्ट्रेट् इत्येतस्य उद्घाटनार्थम् ईरान देशं प्रति प्रत्यादेशं प्रकाशितवान्। असौ जनसञ्चारपटलेषु लिखितवान् यत् ईरान देशस्य समीपं सहमतिं कर्तुम् अथवा स्ट्रेट् इत्येतं जलमार्गम् उद्घाटयितुम् अधुना केवलं 48 घण्टाः अवशिष्टाः सन्ति। असौ स्मारितवान् यत् ईरान देशार्थं पूर्वं 10 दिवसात्मकः कालः एतदर्थं प्रदत्तः आसीत्। असौ प्रत्यादिष्टवान् यत् समयावधेः पूर्तौ सति ईरान देशः गभीरपरिणामान् सम्मुखीकुर्यात्। सहैव युद्धसमाप्तेः कूटनीतिकं समाधानम् अपि असौ पुनः ख्यापितवान्। अवधातव्यः विषयः एषः अपि यत् एतावता ट्रम्प इत्यसौ होर्मुज़ स्ट्रेट् इत्येतस्य उद्घाटनार्थम् ईरान देशार्थं 3 वारं प्रत्यादेशं प्रकाशितवान् अस्ति। एतादृशे काले संयुक्त राज्य अमेरिका देशस्य कथनानुसारं यदि ईरान देशः न आचरेत् तर्हि तदीयानि ऊर्जा केन्द्राणि आलक्ष्य कार्याचरणं भवेदिति। ईरान देशेन संयुक्त राज्य अमेरिका देशस्य राष्ट्रपतेः डोनाल्ड ट्रम्प इत्येतस्य समयबद्धं समाह्वानं निराकृतम्। ईरान सेनायां जनरल पदासीनः अली अब्दुल्लाही अली अबादी इत्यसौ कथितवान् यत् ट्रम्प इत्येतस्य कथनं निराश्रयम् उद्वेगकरं मूर्खतापूर्णं चास्ति। असौ विज्ञापितवान् यत् एतादृशेन समाह्वानेन ट्रम्प इत्येतदर्थं नरककपाटाः उद्घटिताः भवेयुः इति। पश्चिम एशिया क्षेत्रे प्रवर्तमाने संघर्षे ईरान देशे निबद्धाः 45 भारतीयाः मत्स्यपालकाः गतसायं सुरक्षितरूपेण चेन्नईनगरं सम्प्राप्ताः। एते आर्मेनिया मार्गेण भारतं समानीताः। विदेशमन्त्रालयस्य अनुसारेण संघर्षप्रभाविते क्षेत्रे भारतीयनागरिकाणां सुरक्षां सुनिश्चितां कर्तुम् एतत् अभियानं सञ्चालितं गतम्। विदेशमन्त्री मत्स्यपालानां प्रत्यागमनक्रमे सहयोगार्थम् आर्मेनिया प्रशासनं प्रति आभारमपि अव्यक्तवान्। आर्मेनिया देशः ईरान देशे निबद्धानां भारतीय नागरिकाणां प्रत्यानयने सततं सहयोगं कुरुते। मन्त्रालयस्यानुसारेण एतावता सपादैकसहस्राधिकाः भारतीय नागरिकाः ईरान देशतः सुरक्षितरीत्या निष्कासिताः। येषु 96,900 जनाः आर्मेनिया देशं प्राप्ताः सन्ति। 5 प्रदेशेषु निर्वाचन प्रचाराभियानं चरमस्तरे अस्ति। तावत् प्रधानमंत्री मोदी कूच बिहार जनपदे जनसभया पश्चिम बंगाल राज्ये भाजपा दलस्य प्रचाराभियानस्य आरम्भं कुर्यात्। कूच बिहारस्य रासमेला प्राङ्गणे अद्य असौ कूच बिहार जनपदे 8 आसन्देभ्यः
अलीपुरद्वार जनपदे 5 आसन्देभ्यः निर्वाचनरणाय सिद्धेभ्यः भाजपा दलस्य प्रत्याशिभ्यः समर्थनं प्रदातुं प्रचारं कुर्यात्। तावत् केरल राज्ये विधानसभा निर्वाचनानि आलक्ष्य प्रचाराभियानं तीव्रतया प्रवर्तते एव। एतस्मिन् क्रमे प्रधानमन्त्री नरेन्द्र मोदी केरल राज्यस्य तिरुवल्लास्थले राष्ट्रीय जनतान्त्रिक संयुतेः जनसभाम् अपि सम्बोधितवान्। प्रधानमन्त्री तत्र अवदत् एतस्मिन् वारे केरलं राज्ये वायुप्रवाहः भिन्नः अस्ति। राज्ये बृहत्तमं परिवर्तनं भवितुं गच्छति। तत्र प्रधानमन्त्रिणा सविश्वासम् अभाषत। कथितं यत् केरलं राज्ये प्रथमवारं भाजपा NDA दलस्य प्रशासनं सिद्ध्येत्। तेन उक्तं यत् एतस्मै केरलं राज्याय परमेश्वरेण संसाधनानि संभावनाः च प्रदत्ताः सन्ति। पुनरपि राज्यं विकासगतौ पृष्ठे सरति, यदर्थं प्रधानमन्त्रिणा LDF UDF इत्यनयोः प्रशासनं दायित्ववत् अस्ति इति अभिहितम्। LDF UDF की सरकारों ने कभी भी इस क्षेत्र की परवाह नहीं की। यहां कनेक्टिंग रोड्स का हाल बेहाल है। मुझे आपके ही साथी बता रहे थे, यहां कई वर्षों से एक भी बड़ा पुल नहीं बना है। कोट्टयम में मेडिकल कॉलेज की हालत इतनी खराब है कि उसका वर्णन करना मुश्किल है। जहां बेसिक इंफ्रास्ट्रक्चर की ऐसी कमी हो, वहां आपकी क्वालिटी ऑफ लाइफ कैसी होगी, इसका अंदाजा हर कोई लगा सकता है। प्रधानमंत्री नरेन्द्र मोदी उक्तवान् यत् केन्द्रस्य NDA संयुतेः प्रशासनेन केरलं राज्याय UPA प्रशासनस्य तुलनया 5 गुणितम् अधिकं धनं प्रेषितमस्ति। प्रधानमंत्री केन्द्रस्य प्रधानमंत्री आवास प्रधानमंत्री कृषक सदृश योजनाभिः केरलं राज्यस्य जनेभ्यः भूयमानलाभमपि चर्चितवान्। तत्र प्रधानमन्त्रिणा महिला शक्तीकरणस्य NDA संयुतेः प्राथमिकता अपि भृशं कथिता। वैश्विकोर्जापणे अस्थिरतां निध्याय केन्द्र प्रशासनेन सामान्य यात्रिभ्यः गार्हिक विमानन क्षेत्राय च शान्तिसहयोगं दातुं महान् निर्णयः विहितः अस्ति। प्रशासनेन तावत् गार्हिक विमानन समवायेभ्यः एविएशन टर्बाइन इत्येतस्य इन्धनस्य मूल्येषु प्रतिशतं 25 मितात्मिकी वृद्धिः नियता। यद्यपि वैश्विकस्तरे एतस्य मूल्येषु प्रतिशतं 100 मिता अधिकवृद्धिः अनुमीयमाना आसीत्, पेट्रोलियम एंड नेचुरल गैस इत्येतस्य मन्त्रालयस्य अनुसारं निर्णयः एषः वैश्विकोर्जा संकटकारणात् पश्चिमैशिया क्षेत्रे च प्रवर्धमान संघर्षस्थितेः च गृहीतः अस्ति। प्रशासनेन एतदपि स्पष्टीकृतं यत् सार्वजनिकक्षेत्रस्य तैलविपणन निर्माणिभिः नागरिक विमानन मन्त्रालयेन सह सम्मिल्य ATF इत्येतस्य मूल्येषु आशंकितया चरणबद्धरीत्या च वृद्धिः विहिता अस्ति। एतदन्तर्गतं गार्हिक विमानन समवायेभ्यः ATF इत्येतस्य मूल्येषु प्रायः प्रतिशतं 25 मितायाः नाम प्रति लीटर परिमाणे 15 रूप्यकाणां वृद्धिः विहिता अस्ति। एतस्य उद्देश्यं वायवीय सेवायात्रा भाटके अनुमितया अकस्मात् महत्या वृद्ध्या यात्रिकेभ्यः संरक्षण प्रदानम् अस्ति। अथ अवधेयं यत् सहयोगः एषः वैश्विक विमानयात्रायाः मूल्ये न प्रवर्तते, अपितु तत्र विमानसेवा समवायेभ्यः ATF इत्येतस्य पूर्णं वृद्धं वैश्विकस्तरीयं मूल्यं दातव्यमेव इति। केन्द्र प्रशासनं पेट्रोल डीजल LPG इत्येतेषाम् इन्धनानाम् उपलब्धिं सुनिश्चेतुं सततं प्रयत्नं करोति। एतस्मिन् अवसरे प्रशासनेन अनेके परामर्शाः प्रख्यापिताः सन्ति। प्रशासनेन विज्ञापितं यत् इन्धनस्य पर्याप्तापूर्तिव्यवस्था उपलब्धा अस्ति, अतः कथमपि समुद्वेगपरात् क्रयणात् जनाः दूरं सन्तिष्ठन्ताम् इति। वस्तुसेवाकर संग्रह विषये विशिष्य तथ्यानि सम्मुखम् आयातानि सन्ति सद्य एव। तावद् वस्तुतः ऐषमः मार्च मासे वस्तुसेवाकर संग्रहे महती वृद्धिः अंकिता। प्रशासनस्य आकलनानुसारं वस्तुसेवा संग्रहः प्रतिशतं पादोननवमितं संवर्ध्य 2 लाख कोटि रूप्यकराशेः अधिकं संवृत्तः। प्रशासनेन प्रकाशितेषु नवीनेषु आकलनेषु वृद्धिः एषा गार्हिक विक्रयायाताभ्यां कर संग्रहस्य आधिक्यात् अभवत्। गताब्दे सकलः अपि वस्तुसेवाकर संग्रहः वस्तुतः
2,00,000,000 17,00,000,000 न्यूनः आसीत्। आकलनानाम् अनुसारेण गार्हिकराजस्वं हि प्रायः षण्मितं संवर्ध्य 1,50,00,000,000 अधिकम् अभवत्। यद्यपि आयातेन प्राप्तं राजस्वं प्रायः 18 संवर्ध्य 54,00,000,000 जातम्। आकलनानाम् अनुसारेण मार्च मासे अर्थ प्रत्यावर्तनपरः राशिः प्रायः 14 संवर्ध्य 22,00,000,000 अभवत्। अर्थ प्रत्यावर्तन समायोजनात् पश्चात् वस्तुसेवाकर राजस्वं पादोन 2,00,000,000 अभवत्, यद् हि वार्षिकाधारेण 8.2 वृद्धिं दर्शयति। ऐषमः वित्तसत्रे सकल वस्तुसेवाकर संग्रह राजस्वं 8.3 संवर्ध्य सपाद 22,00,000,000 अधिकम् अभवत्। अर्थ प्रत्यावर्तनस्य समायोजनस्य पश्चात् राजस्वं 7.1 संवर्ध्य प्रायः 2,50,00,000,000 अभवत्। तावत् हिमाचलप्रदेशस्य कुल्लू जनपदे पर्यटकैः पूर्णं यात्रिणां बस् यानं स्खलित्वा खात्यां पतितम्। अस्यां दुर्घटनायां 4 जनाः दिवङ्गताः अथ 14 जनाः गभीरतया व्रणिताः। तत्र मृतकेषु महिलाद्वयमपि सम्मिलितमासीत्। वाहने बालकद्वयं समेत्य 22 जनाः यात्रां कुर्वन्ति स्म। एतस्मिन् प्रकरणे आरक्षिभिर्ज्ञाप्यते यत् प्रायः 18 पर्यटकाः सुरक्षिताः अथ 14 व्रणिताः औषधादिभिः सामुदायिकस्वास्थ्यकेन्द्रे सततम् उपचर्यन्ति। भारतीय पुरुषवर्गीय क्रिकेट दलम् ऐषमः जुलाई मासे जिम्बाब्वे दलं विरुद्ध्य त्रिस्पर्धात्मकीं 20-20 प्रारूपान्विताम् अन्ताराष्ट्रिय श्रृङ्खलां क्रीडेत्। सर्वाः तिस्रः अपि स्पर्धाः हरारी क्रीडा क्लब् इत्याख्ये क्रिकेट क्रीडाप्राङ्गणे आयोजिताः स्युः। श्रृङ्खला समारम्भः जुलाई मासस्य 23 दिनाङ्कतः स्यात्। ततः 4 दिवसाभ्यन्तरे एव अन्ये 2 स्पर्धे अपि क्रीडिते स्याताम्। भारतीयदलाय जिम्बाब्वे दलं विरुद्ध्य क्रिकेट क्रीडा श्रृङ्खला एषा तस्मिन् समये नियता यदा प्रमुखान्ताराष्ट्रियायोजनेषु दलप्रबन्धनम् उद्दिश्य प्रतिष्ठितानां क्रीडकानाम् अपेक्षया नूतनेभ्यः युवक्रीडकेभ्यः अवसरः प्राप्यते। एतेन दलस्य संयोजने परिवर्तनं नूतनक्रीडकानां च परीक्षणं सर्वदा साधितं भवेत्। ध्यातव्यमस्ति यत् भारतीयदलेन अन्तिमवारं 24-उत्तर-2000 जिम्बाब्वे दलं विरुद्ध्य क्रीडितम् आसीत्, यत्र द्वयोः अपि दलयोः मध्ये 5 स्पर्धात्मकी 20-20 श्रृङ्खला जाता आसीत्। तावत् ऐषमः श्रृङ्खला समायोजनात् परं जिम्बाब्वे दलं 27-2000 जनवरी मासे भारतम् आगच्छेत्। यदा स्पर्धा त्रयान्विता एकदिवसीया अन्ताराष्ट्रिय श्रृङ्खला सम्पद्येत ताश्च स्पर्धाः कोलकाता, हैदराबाद, मुम्बै नगरेषु अनुष्ठिताः स्युः। अनतिचिरमेव भारतीयं पदकन्दुकदलं हाङ्काङ्ग् दलं विरुद्ध्य 1 गोलकाङ्कापेक्षया 2 गोलाङ्कं समर्ज्य फीफा इत्येतस्य श्रेणीक्रमे 5 स्थानपरम् ऊर्ध्वम् आगतवत्। भारतीयदलम् अधुना 41-100 स्थानात् 36-100 स्थाने आगतमस्ति। श्रेणीगत क्रमोन्नतिः एषा एशिया क्षेत्रे संयुक्तरूपेण तृतीयः दलगतः बृहत्तर परिष्कारः अस्ति, यस्मिन् म्यांमार, लाओस इत्येते दले अपि सम्मिलिते स्तः। हाङ्काङ्ग् दलं विरुद्ध्य स्पर्धायां रयान् विलियम्स्, आकाश मिश्र इत्येताभ्यां प्रथमे द्वितीये च अर्धशत्रयोः गोलकं विधाय भारतदलाय विजयः दापितः। खालिद जमील इत्यस्य मुख्य प्रशिक्षकत्वे अथ गृहप्राङ्गणे च भारताय विजयः एषः प्रथमः सिद्धः। एतद् वार्ता संस्करणम् इदानीं सम्पद्यते। अभिनवाभिर्वार्ताभिः सह वयं पुनरुपस्थास्यामः। तावद् मङ्गलं भूयात्।